सर्वमेकं सर्वतस्मृतवाच्यतिष्ठादशाङ्गोलम् पुरुष एवेदघं सर्वं यद्भूतं यच्च भाव्यम् उतामृतवशेषानो यदन्येनातिरोहति हेतावानस्य महिमा घोष्यायां च पुरुषपादोष विश्वभूतानि त्रिपादशामृतं दिवे त्रिपादोर्ध्व उदयत्पुरुषः पादोषे भवत्पुनः ततो विक्वं व्यक्रामत्साशनानशने अभेदतो विराड जायत विराजो अधिपूरुषः सजातो अत्यर्च्यत पश्चात् भूमिमतो पुरा तस्माद्यज्ञात् सर्वभूतः संवृतं मृगराजम् पशून्ताञ्चक्रे वायुव्यानारण्य रम्याच ये तस्माद्यज्ञात् सर्वभूतः सामानि जगनिरे छन्दा घोषि जगनिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त ये केशोभया भावोह जगनिरे तस्माज्जाता अजावयः तञ्जग्न्यम्बरे प्रोक्षन्न पुरुकञ्जातमकृतः येन देवा अयजन्त साध्यारिघयश ये यत्पुरुकं व्यदलोकदिनाभ्यकृपयन् मुगङ्गिमस्यासे किं बाहो किमोरोपाद उच्चेदे ब्राह्मणश्च मुखवासीर्वा भूराजन्यः कृतः पूरोदशयद्वैश्य पद्भ्याङ्गोशोद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुष्य प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगो कृष्णोऽयोः समवर्तत पद्भ्याम्बो विद्विषः श्रोत्रा तथा लोकान् जगुरुकेण हविका देवा जज्ञवदन्वत वसन्तोष्यासीद चन्द्रिग्म इन्द्मः शरद्धवीजप्तान्नपरिधयत्रे सप्ततविनः हृदाः देवा जज्ञं तन्नवाना अवग्नं पुरुषं पशुं जघ्नेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नः तं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः क्रियासंवृतः पृथिवीरसा च विश्वकर्मणः समवर्तताग्रे तस्यस्पष्टां विदधद्रोपमेचितं वर्तस्यते भक्तमाजानमग्रे वेदाहमेतं पुरुषं महान्तमः द्विजवर्णन्तमसः तमेव विदित्वाति मृत्युमेति नान्यपहन्त विजगेयनाय प्रजापति शरदि गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ते धीरास्तस्मिन् हतस्रुभुवनानि विश्वा देवानां पुरोहिता पूर्वजो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यादश देव असन्वसे श्रीशते लक्ष्मी च वज्ञो भवरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातं मैष्णन्निगाण मुम्मैकाण सर्वलो